इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। अद्य विश्व जल दिवसः आचर्यते। प्रधानमन्त्री नरेन्द्र मोदी अत्रावसरे प्रत्यपादयत् यत् जलं सभ्यतानां जीवनरेखा अस्तीति, तथा च आगामी सन्ततिभ्यः जलसंरक्षणम् आवश्यकं वर्तते इत्यपि कथितवान्। सर्वोच्च न्यायालयेन उक्तं यत् न्यायाधीशस्य यशवन्त वर्मणः इलाहाबाद उच्च न्यायालये स्थानान्तरणस्य प्रस्तावः आन्तरिक निरीक्षण प्रक्रियातः पृथक् अस्तीति। बिहार राज्यम् अद्य स्वकीयः स्थापना दिवसः परिपालयति। अवसरेऽस्मिन् राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी च जनेभ्यः शुभकामनाम् अयच्छताम्। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ पूर्व राष्ट्रपतिं जो बाइडन इत्येनं, पूर्वोपराष्ट्रपतिं कमला हैरिसम् इत्येतां, पूर्व विदेशमन्त्रिणं हिलेरी क्लिंटनं समेत्य अन्येषां सुरक्षासम्बद्धाः अनुमतीः निरस्तीकृतवान्। अपि च इण्डियन प्रीमियर लीग क्रिकेट प्रतियोगितायाः 18 संस्करणम् अद्यारभ्य कोलकाता नगरस्य ईडन गार्डन्स क्रीडाङ्गणे समारभते। अथ वार्ताः विस्तरेण। अद्य विश्व जल दिवसः आचर्यते। अयं दिवसः स्वच्छ जलस्य महत्त्वं प्रकाशयति, जलसम्पदेः सुस्थिर प्रबन्धनं च पोषयति। विश्वव्यापिनः जलसङ्कटस्य निवारणार्थं जागरूकतां संवर्धयितुं च वैश्विकायोजनस्यास्य लक्ष्यम् अस्ति। अस्मिन् वर्षे विश्व जल दिवसस्य विषयः हिमनदीनां संरक्षणम् इति अस्ति, यत् वैश्विक जलापूर्तिं निर्वोढुं हिमनदीनां महत्वपूर्णां भूमिकां, जलवायु परिवर्तनस्य सम्मुखे संरक्षणोपायानां तात्कालिकीम् आवश्यकतां च अवधानं करोतीति। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य विश्व जल दिवसे जलसंरक्षणाय, सुस्थिर विकासाय च देशस्य प्रतिबद्धता पुनरुद्घाटिता। सामाजिक सन्देश पटले एकस्मिन् अयं जलसंरक्षणस्य महत्त्वं प्रकाशयन् दृश्याङ्कनमेकं विनिमयीकृतवान्। जलं सभ्यतानां जीवनरेखा अस्तीति इत्यपि असौ अवधानं दत्तवान्, तथा च आगामी सन्ततिभ्यः जलसंरक्षणम् आवश्यकतां प्रतिपादितवान्। हो सकता है आप अभी जहां हो वहां पानी पर्याप्त मात्रा में उपलब्ध हो, लेकिन आपको उन करोड़ों लोगों को भी हमेशा याद रखना है जो जल संकट वाले क्षेत्रों में रहते हैं। कुंभ से प्रेरणा लेते हुए हमें नदी उत्सव की परंपरा को नया विस्तार देना हो। इससे वर्तमान पीढ़ी को पानी का महत्व समझ आएगा, नदियों की साफ सफाई को बल मिलेगा, नदियों की रक्षा हो। जलशक्ति मन्त्री सीआर पाटिलः प्रावोचत् यत् जलसङ्कटं वैश्विकचिन्तनमिति जातं, परञ्च भारतेन समाह्वानमेतत् अवसरे परिवर्तितम्। श्रीपाटिलः अत्रावसरे हरियाणा राज्यस्य पंचकुलायाः ताऊ देवीलाल क्रीडाङ्गणे देशव्यापिनः जलशक्ति अभियानस्य कैच द रेन इत्याख्यस्य शुभारम्भं कृतवान्। नैकेषां मन्त्रालयानां सहयोगेन प्रचाल्यमानस्य अस्य अभियानस्य प्रयोजनं 48,000 जनपदेषु वर्षाजलसञ्चयनं, भूजल पुनर्भरणं, जलसंरक्षणं च वर्तते। एतदतिरिच्य श्रीपाटिलः नदी, निर्झर, अरण्यानां मध्ये पारिस्थितिक सम्बन्धं प्रबलीकृत्य जल जंगल जन एक प्राकृतिक बन्धन अभियान इत्यभिनामधेयकस्य शुभारम्भम् अपि कृतवान्। जल जीवन मिशन के द्वारा पानी दिया जाता है, इसकी वजह से लाखों बच्चों को मौत से बचा पाए हैं। 4 लाख से ज्यादा लोगों को डायरिया होने से बचा पाए। करीब 8.5 लाख करोड़ रुपया लोगों का जो आरोग्य में खर्च होता था, उसमें भी बचत हुई है। सर्वोच्च न्यायालयेन उक्तं यत् न्यायाधीशस्य यशवन्त वर्मणः इलाहाबाद उच्च न्यायालयं प्रति स्थानान्तरणस्य प्रस्तावः तस्य विरुध्य प्रचलित निरीक्षण प्रक्रियातः पृथक् अस्तीति। दिल्ली उच्च न्यायालयस्य न्यायाधीशस्य यशवन्त वर्मणः गृहात् तथा कथितस्य धनराशेः प्राप्तेः प्रतिवेदनस्यानन्तरं वक्तव्यमिदं समागतम्।
सर्वोच्च न्यायालयेन प्रोक्तं यत् भारतस्य मुख्य न्यायाधीशः सर्वोच्च न्यायालयस्य च 4 वरिष्ठतम न्यायाधीशाः गुरुवासरे अस्य प्रस्तावस्य परीक्षणं कृतवन्तः। तदनन्तरं सर्वोच्च न्यायालयस्य परामर्श न्यायाधीशाय सम्बद्धानां उच्च न्यायालयानां मुख्य न्यायाधीशेभ्यः न्यायाधीशाय यशवन्त वर्मणे च पत्राणि विलिखितानि। प्राप्तानां प्रतिक्रियाणां परीक्षणं भविष्यति, ततः परं निर्णयो भविष्यति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। बिहार राज्यम् अद्य स्वकीयः 13,अधिकैकशततमः स्थापना दिवसः परिपालयति। ब्रिटिश कालावधौ 12,990 वर्षे मार्च मासे 22 दिनाङ्के बिहार राज्यं बंगालप्रदेशात् पृथक् भूत्वा नूतन राज्यरूपेण अस्तित्वम् अवाप्नोत्। अयमेव दिवसः बिहार दिवसत्वेन आचर्यते। वर्षस्यास्य बिहार दिवसस्य विषयो वर्तते उन्नत बिहारः, विकसित बिहारः। अवसरेऽस्मिन् राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी च जनेभ्यः शुभकामनाः अयच्छताम्। महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः अद्य अघोषयत् यत् नागपुर जनपदे सद्यः एव घटितायाः हिंसायाः समये कृतायाः सम्पत्तिक्षतेः क्षतिपूर्तिं भविष्यति। एतां क्षतिपूर्तिं च उत्तरदायिनः जनाः एव विधास्यन्ति। यदि ते असमर्थाः भविष्यन्ति क्षतिपूर्तये, तर्हि तेषां सम्पत्तिः अधिगृहीतव्या भविष्यति। वरिष्ठाधिकारिभिः साकम् एकस्य समीक्षोपवेशनस्य पश्चादेव आरक्षायुक्तालये वार्ताहर सम्मेलने वदन् श्री फडणवीसः अब्रवीत् यत् क्षतिपूर्तिं 3 दिवसेषु भविष्यति। अस्य कृते प्रयासः अपि विधीयते। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ पूर्वराष्ट्रपतिं जो बाइडेन इत्येनं, पूर्वोपराष्ट्रपतिं कमला हैरिस इत्येतां, पूर्वविदेशमन्त्रिणं हिलेरी क्लिंटनं समेत्य व्हाइट हाउस इत्येतस्य भवनस्य अनेकेषां पूर्ववरिष्ठानां अथ च राष्ट्रिय सुरक्षाधिकारिणां सुरक्षासम्बद्धाः अनुमतीः निरस्तीकृतवान्। व्हाइट हाउसद्वारा ह्यः सुरक्षाभिकरणप्रमुखेभ्यः प्रेषिते एकस्मिन् पत्रे ट्रम्प इत्यसौ सम्पादितवान् यत् अद्यारभ्य एतेषां समेषां कृते महत्वपूर्ण सर्वकारीय पत्राणि यावत् प्राप्तेः अनुमतिः नैव प्रदातव्या। असौ प्रत्येकस्मै कार्यकारी विभागाय अभिकरणप्रमुखाय च एतैः नेतृभिः प्राप्ताः सक्रिय सुरक्षानुमतयः नष्टीकर्तुं निर्देशम् अपि प्रख्यापितवान्। नामीबिया देशे नेटुम्बो नन्दी नदैतवा इत्येषा देशस्य प्रथमत्वेन महिला राष्ट्रपतित्वेन शपथवचनं स्वीकृतवती। 72-वर्षीया एषा नेत्री विगतवर्षे नवम्बरमासे 58% यावत् मतदानैः सह राष्ट्रपतिपदाय चिता जाता। नन्दी नदैतवा इत्येषा नांगोलुम्बुम्बा इत्येतस्य स्थानं समागतवती, यो हि 24,200 वर्षे फरवरी मासे राष्ट्रपतेः हेजगिंगोबस्य मृत्योः अनन्तरं अल्पाधिक राष्ट्रपतेः रूपेण कार्यं कृतवान्। अवधेयास्पदं वर्तते यत् नन्दी नदैतवा 90,990 वर्षात् सांसदः अस्ति, अपि च नामीबिया देशस्य विदेशमन्त्रित्वेनापि कार्यभारं स्वीकृतवती। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः कार्याकलापैः संवलितस्य संस्कृत साप्ताहिकीति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः रविवासरे अर्थात् श्वः मध्याह्ने 1:30 भविष्यति। कृपया शृण्वन्तु। इण्डियन प्रीमियर लीग इत्येतस्यां प्रतियोगितायाः 18मं संस्करणम् अद्यारभ्य समारभते। कोलकाता नगरस्य ईडन गार्डन्स क्रीडाङ्गणे अद्य आरम्भिके द्वन्द्वे वर्तमान विजेतुः कोलकाता नाइट राइडर्स दलस्य सामुख्यं रॉयल चैलेंजर्स बेंगलुरू इत्येतद्दलेन साकं भविष्यति। इति वार्ताः।